अष्टात्रिंशः सर्गः ततः स वाक्येन तोषितः सेतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः युक्तरूपं त्वया देवी भाषितं शुभदर्शने सदृशं स्त्रीस्वभावस्य साध्वीनां विनयस्य च स्त्रीत्वान्नत्वं समर्थासि सागरं व्यतिवर्तितुम् मामधिष्ठाय विस्तीर्णं शतयोजनमायतं द्वितीयं कारणं यच्च भ्रविशे विनयान्विते रामादन्यस्य नार्हामि संसर्गमिति जानकी ये तत्ते देवी सदृशं पत्न्यास्तस्य महात्मनः काह्यन्यात्वामृते देवे भूयात् वचनमीदृशम् श्रोष्यते चैव कक्कुस् सर्वं निरवशेषतः चेष्टितं यत् त्वया देवी भाषितं च ममाग्रतः कारणैर्बहुभिर्देवे रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत्समुदीरितम् लङ्काया दुष्प्रवेशत्वात् दुस्तरत्वान्महो दधेः सामार्त्यादात्मनश्चैव मयै इच्छामि त्वाम् समानेतुम् अद्यैव रघुनन्दिना गौरस्नेहेन भक्त्या च नान्यथा तदुदाहृतं यदी नोत्सहसे यातुं मया सार्धमणिन्दिते अभिज्ञानम् प्रयच्छ त्वं जानीयात्राघवो हि यत् एवमुक्ता हनुमता सीता सुरसुतोपमा वचनं वाच्चा मन्दं बाष्पप्रगृतिताक्षरम् इदं श्रेष्ठमभिज्ञानं भ्रूयास्त्वं तु मम प्रियं शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पदे तापसाश्रमवासिन्याः प्राज्यमूलमलोदके तस्मिन् सिद्धाश्रिते देशे मन्दाकिन्यविधूरतः तस्योपवनखण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिले क्लिन्नो ममाङ्के समुपाविशः ततो मां समायुक्तो वायसपर्यतुण्डयत् महं लोष्टमुद्यम्य वारयामि स्म वायसम् धारयन् स च माम् काकस्तत्रैव परिलीयते न चाप्युपारवन्माम् सा भक्षार्थी बलीभोजनः उत्कर्षन्त्याम् च रशनाम् क्रुद्धाया मये पक्षिने समाने च वसने ततो दृष्टा त्वया हम त्वया विहसिता चाहम क्रुद्धा संलज्जिता तदा भक्षय गृद्धेन काकेन दारिता त्वामुपागता ततश्रान्ताहमुत्सङ्गमासीनस्य तव विषम् क्रुध्यन्त्येव प्रहोष्टेन त्वयाहं परि सान्त्विता बाष्पूर्णमुखी चक्षुषि परी लक्षिताहं लक्षिताहम् त्वया नाथ वायसेन प्रकोपिता परिश्रमा च सुप्ताहे स्म्यहं चिरम् पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः सत्तत्र पुनरेवाथ वायससमुपागमत् ततः सुप्तप्रबुद्धां मां रघवाङ्का समुत्थिताम् वायससहसागम्य वेददारस्तनान्तरे पुनः पुनरतोत्पत्य विददारस माम् भृशम् ततः समुत्थितो रामो मुक्ते शोणितबिन्दुभिः समाम् दृष्ट्वा महाबाहोर्वित्तुन्नां स्तनयुस्तदा आशीविष इव क्रुद्धः श्वसन्वाक्यमभाषत केन ते नागनासोरु वीक्षतं वै स्थनान्तरं क्रीडति स्वरोषेण पञ्चवक्त्रेण भोगिना वीक्षमाणस्ततस्तम्बैवायसं समवैक्षत नखेसरोधीरैस्तिक्ष्णैर् मामेवाभिमुखं स्थितम् पुत्र किल सचक्रस्य वायसपतताम्बरः धरान्तरं गतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन्महाबाहुः कोपसम्भर्तिक्षणः यसेतवाक्रोरा मति मती मतांबर सदर्भ संस्तरा गृह्य ब्रह्मणोस्त्रेण योजय सदीप्तव कालाग्नेज्वालामुखो सतम सदीत चिक्षेपर्भं तम वायस प्रति ततस्तो वायसन्दर्भः सम्भरेणो जगामः अनुसृष्टस्तदा जगाम विविधं गतिं त्राणकाम इमं लोकं सर्वं वै चारह चारः सपित्रा च परित्यक्तः सर्वैश्च परमर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः सतं निपतितं भूमौ शरण्यः शरणागतम् अधार्हमपि ककुत्स्तः कृपया पर्यपालयत् परिध्यूनं विवरणं च पतमानं तमब्रवीत् मोघमस्त्रं न शक् ्रामं कर्तुं तदुच्यतां ततस्तस्याक्षि काकस्य हिनस्ति स्म स दक्षिणं दत्वा तु दक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्ट स्तेन वीरेण प्रतिपेदे स्वमालयं मत्कृते काकमात्रेऽपि ब्रह्मास्त्रं समुदीरितं कस्माद्यो माहरत्वत्तः क्षमासे तं महीपते स कुरुष्व महोत्साहां कृपां मयि त्वया नाथवतीनाथ ह्यनाथ इव दृश्यते आन्द्रुशंस्यम्परोधर्मस्त्वत्त मय श्रुतम् जानामि त्वां महावीर्यं महोत्साहं महाबलम् अपारवारमक्षोभ्यम् सागरोपमम् भर्तारं ससमुद्राया धरण्या धरण्य वासवोपमम् एवमस्त्रविदां श्रेष्ठो बलवान् सत्त्ववानपि किमर्थमस्त्रं रक्षसो न योजयसि राघव नन्नघानापि गन्धर्वा नः सुरा न मरुद्गणाः रामस्य समरे वेगं शक्ता समीहितुम् तस्य वीर्यवतः कच्चित् यद्यस्ते मयि सम्भ्रमः किमर्थं न शरैस्तिक्ष्णैः क्षयं नयते रक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न माम् वीरः परित्रातीमा बलः यदि तौ पुरुषव्याघ्रो सुराणामपि दुर्दर्शौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन्महदस्ति न संशयः समर्थवि तौय तो नवेक्षे परो वैदेह वचनम शुवा करुण साश्रुभाषितताब्रवीन्महाज वे मुखो रामो देवी सत्येन ते रामे दुखा भी पन्ने तो लक्ष्मण परे तप्यते कथंचित भवति दृष्टा न काल परे शोचितुम् इमं मुहूर्तं दुःखानाम् अन्तं द्रक्ष्यसि शोभने ताबुभौ पुरोषव्याघ्रौ राजपुत्रौ महाबलौ स्वदर्शनकृतोत्साहो लोकां भस्मी करिष्यतह हत्वा च समरक्रूरं सह बांधवम् रघुवस्तां विशालक्षे सुमांपुरीं प्रतिनिष्यति ब्रूहि द्राघववचो लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयो वा समागताः इत्युक्तवते तर्हि तस्मिंश्च सीता पुनरथाब्रवीत् कौसल्यालोकभर्तारं सुषुवेयं मनस्विनी तं ममार्थे सुखं पृच्छ शिरसाच्छाभिवादय स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यं च विशालायां पृथिव्यामपि दुर्लभं पितरं मातरं चैव सम्मान्याभिप्रसाद्य च, सम्मान्या च अनुप्रव्रजितो रामं सुमित्र येन सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छते काकुत्स्थं भ्रातरं पालयन् वने सिंहस्कन्धो महाबाहोर्मनस्वे प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मां समाचरत् ह्रियमाण तदा वीरो न तो मां वेदलक्ष्मण वृद्धपी लमीवांशक्तों न बहुभाषिताजपुत्र प्रियसृष्ट सदृश्वशूर से मे मतरो नि भ्रता से लक्ष्मण नियुक्तो धुरी यस्यां तु तामुद्वहति वीर्यवान् यं दृष्ट्वा रघवो नैव वृत्तमार्यमनुस्मरत् सम्ममार्थाय कुशलं वक्तव्यो वचनान् मम मृदुर्नित्यं शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठदुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्वाहे प्रमाणं हरियूथप राघवस्त्वत्समारम्भान्मयि यत्नपरो भवेत् इदं ब्रोयाश्च मेनाथं शूरं रामं पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मज ओध्वम् मासान्न सत्येनाहं सत्येनाहम्ब्रवीमि ते रावणेनोपरुद्धां मां निकृत्य पापकर्मणा त्रातुमर्हसि वीरत्वं पातालादिव कौशिकीम् ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदयो राघवायेति सीता हनुमते ददो प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास नह्यस्य प्राभवद्भुजः मणिरत् ं कपिवरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा पार्श्वतस्थितः हर्षेण महता युक्तः सीतादर्शनजेन सह हृदयेन गतो रामं लक्ष्मणं च सलक्षणम् मणिवरमुपगृह्य तम महाह जनक नृपात्मजया धृत प्रभावात् पवनावधूत मुक्त सुखितमना प्रति संक्रम प्रपेदे इत्याशी श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे अष्टात्रिंशः